ओम श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्विंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षड्विंशे पाठे वयम् आदौ तावत् दूरम् आचष्टे इत्येतस्मिन् अर्थे दवयति इति रूपं पठितवन्तः, नाम इत्यादीनि क्रियापदानि तत्र पठितवन्तः। तत्र तदेव स्थूलदुरु इत्यादीनां यणादिपरं लुप्यते, पूर्वस्य च गुणः इति व्यवस्था दृष्टा। काव्यप्रयोगः अत्र साधितः। तत्र कश्चन काञ्चित् शङ्काम् उपस्थाप्य कथं तर्हि दूरयति अवनते विवस्वति इति, दूरम् अतति अयते वा दूरात् दूरातं कुर्वती इत्यर्थः। नाम तत्र शत्रन्तः प्रयोगः अयं दूरयति इति भवति इति उक्तं। दूरयति इति दूराति इति णिन्तस्य नामधातोः। ततः अग्रे युवानम् आचष्टे इत्येतस्मिन् अर्थे यवयति इति रूपं साधितम्। अत्र कनादेशपक्षे कनयति इत्यपि भवति, तदपि साधितं। युवाल्पयोः कन्यत्रस्यामित्यनेन विकल्पेन कन् भवति इत्यपि मूले एव स्मारितं। ततः अन्तिकम् आचष्टे इत्येतस्मिन् अर्थे नेदयति इति रूपं साधितं। तत्र अन्तिकबाढयोर्नेदसाधुः इत्यनेन नेदादेशः भवति, अतः नेदयति इति भवति। ततः बाढम् आचष्टे इत्येतस्मिन् अर्थे साधादेशे सति साधयति इति रूपं साधितं। प्रशस्यम् आचष्टे इत्येतस्मिन् अर्थे प्रशस्ययति इत्यादीनि रूपाणि उक्तानि। तत्र सिद्धान्तः दृष्टः यत् इह सज्जौ न उपसर्गस्य पृथक्कृतेः इति। ततः वृद्धम् आचष्टे इत्येतस्मिन् अर्थे जज इत्यनेन जादेशे सति नैव वृद्धस्य च इत्यनेन सूत्रेण जादेशे सति जापयति इत्यादीनि रूपाणि साधितानि। ततः प्रियम् आचष्टे इत्येतस्मिन् अर्थे तत्र प्रियस्थिरस्फिरोरु इत्यादिसूत्रेण प्रादेशे सति प्रापयति इत्यादीनि रूपाणि साधितानि। स्थिरम् आचष्टे इत्यनेन स्थिरशब्दस्य स्थादेशे सति स्थापयति इत्यादीनि रूपाणि साधितानि। ततः स्फिरम् आचष्टे इत्येतस्मिन् अर्थे स्फिर इति शब्दस्य स्फ इति आदेशे सति स्फाययति इत्यादीनि रूपाणि साधितानि। ततः उरुम् आचष्टे इत्यनेन इति अर्थे उरुशब्दस्य वरादेशे सति वरु इति आदेशे सति तत्र उपधः वृद्धिविकल्पमतं पुरस्कृत्य, नाम माधवमतमपि पुरस्कृत्य वरयति वारयति इत्यादीनि च रूपाणि अस्माभिः साधितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। वृद्धं जापयतीति वृद्धस्य चेति वृद्धशब्दस्य जादेशे वृद्धौ पुगिति भावः प्रियस्थिर इति सूत्रक्रमेणोदाहरति। प्रियं प्रापयतीति प्रियशब्दस्य प्रादेशे वृद्धिः पुक् स्थापयतीति स्थिरशब्दस्य स्थादेशे वृद्धिपुकौ वरयति वारयतीति उरुशब्दस्य वर् संज्ञापूर्वकविधेः नित्यत्वात् उपधा वृद्धिविकल्प इति भावः इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तिङन्ते नामधातुप्रकरणस्य षड्विंशः पाठः प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते नामधातुप्रकरणस्य सप्तविंशः पाठः, अन्तिमश्चायं पाठः अस्मत्क्रमे आरब्धो भवति। तत्र अग्रे कथयति व्याख्याता बङ्हयति इति। मूले पश्यामश्चेत् बहुलं बङ्हयति इति नाम प्रकृते। तदेव अत्र बहुल इति यः शब्दः वर्तते तस्य शब्दस्य स्थाने बङ्ह इति आदेशः प्रियस्थिरस्फिरोर्बहुल इत्यादि सूत्रद्वारा भवति।
कथयति बहुलस्य बङ्हादेशः इति व्याख्याता अपि कथयन्नस्ति। णिचि बङ्हि इति धातुः सिद्धः भवति। अस्य धातोः रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे बङ्हयति बङ्हयतः बङ्हयन्ति, बङ्हयसि बङ्हयत्थः बङ्हयथ, बङ्हयामि बङ्हयावः बङ्हयामः। आत्मनेपदपक्षे बङ्हयते बङ्हयेते बङ्हयन्ते, बङ्हयसे बङ्हयेथे बङ्हयद्धे, बङ्हये बङ्हयावहे बङ्हयामहे। लिटि परस्मैपदपक्षे बङ्हयाञ्चकार बङ्हयाञ्चक्रतुः बङ्हयाञ्चक्रुः, बङ्हयाञ्चकर्थ बङ्हयाञ्चक्रतुः बङ्हयाञ्चक्र, बङ्हयाञ्चकार बङ्हयाञ्चक्र बङ्हयाञ्चकृव बङ्हयाञ्चकृम। ततः भुवि लिटि बंहयां बभूव बंहयां बभूवतुः बंहयां बभूवुः, बंहयां बभूविथ बंहयां बभूवथुः बंहयां बभूव, बंहयां बभूव बंहयां बभूविव बंहयां बभूविम। असिलिटि बंहयामास बंहयामासतुः बंहयामासुः, बंहयामासिथ बंहयामासतुः बंहयामास, बंहयामास बंहयामासिव बंहयामासिम। ततः आत्मनेपदपक्षे बंहयाञ्चक्रे बंहयाञ्चक्राते बंहयाञ्चक्रिरे, बंहयाञ्चकृषे बंहयाञ्चक्राथे बंहयाञ्चकृड्वे, बंहयाञ्चक्रे बंहयाञ्चकृवहे बंहयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे बंहयिता बंहयितारौ बंहयितारः, बंहयितासि बंहयितास्थः बंहयितास्था, बंहयितास्मि बंहयितास्वः बंहयितास्मः। आत्मनेपदपक्षे बंहयिता बंहयितारौ बंहयितारः, बंहयितासे बंहयितासाथे बंहयिताद्वे, बंहयिताहे बंहयितास्वहे बंहयितास्महे। ततः लृटि परस्मैपदपक्षे बंहयिष्यति बंहयिष्यतः बंहयिष्यन्ति, बंहयिष्यसि बंहयिष्यत्थः बंहयिष्यथ, बंहयिष्यामि बंहयिष्यावः बंहयिष्यामः। आत्मनेपदपक्षे बंहयिष्यते बंहयिष्येते बंहयिष्यन्ते, बंहयिष्यसे बंहयिष्येथे बंहयिष्यद्वे, बंहयिष्ये बंहयिष्यावहे बंहयिष्यामहे। लोटि परस्मैपदपक्षे बंहयतु बंहयतात् बंहयतां बंहयन्तु, बंहय बंहयतात् बंहयतं बंहयत, बंहयानि बंहयाव बंहयाम। आत्मनेपदपक्षे बंहयतां बंहयेतां बंहयन्तां, बंहयस्व बंहयेथां बंहयध्वं, बंहयै बंहयावहै बंहयामहै। ततः लङि परस्मैपदपक्षे अबंहयत् अबंहयताम् अबंहयन्, अबंहयः अबंहयतम् अबंहयत, अबंहयाम् अबंहयाव अबंहयाम। आत्मनेपदपक्षे अबंहयत अबंहयेताम् अबंहयन्त, अबंहयथाः अबंहयेथाम् अबंहयध्वम्, अबंहये अबंहयावहि अबंहयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे बंहयेत् बंहयेतां बंहयेयुः, बंहयेः बंहयेतं बंहयेत, बंहयेयं बंहयेव बंहयेम। आत्मनेपदपक्षे बंहयेत बंहयेयातां बंहयेरन्, बंहयेथाः बंहयेयाथां बंहयेध्वं, बंहयेय बंहयेवहि बंहयेमहि। आशीलिङ्गि परस्मैपदपक्षे बंह्यात् बंह्यात् बंह्यास्तां बंह्यासुः बंह्याः बंह्यास्तं बंह्यास्त, बंह्यासं बंह्यास्व बंह्यास्म। आत्मनेपदपक्षे बंहयिषीष्ट बंहयिषीयास्तां बंहयिषीरन्, बंहयिषीष्ठाः बंहयिषीयास्थां बंहयिषीढ्वं, बंहयिषीय बंहयिषीवहि बंहयिषीमहि। लुङि परस्मैपदपक्षे अबबंहत् अबबंहताम् अबबंहन्, अबबंहः अबबंहतम् अबबंहत, अबबंहम् अबबंहाव अबबंहाम। आत्मनेपदपक्षे अबबंहत अबबंहेताम् अबबंहन्त, अबबंहथाः अबबंहेथाम् अबबंहध्वम्, अबबंहे अबबंहावहि अबबंहामहि। लृङि परस्मैपदपक्षे अबंहयिष्यत् अबंहयिष्येताम् अबंहयिष्यन्त, अबंहयिष्यन् पुनः वदामि अबंहयिष्यत् अबंहयिष्यतम् अबंहयिष्यताम् अबंहयिष्यन् इति प्रथमः, अबंहयिष्यः अबंहयिष्यतम् अबंहयिष्यत इति मध्यमः, अबंहयिष्यम् अबंहयिष्याव अबंहयिष्यामः इति च उत्तमः।
अग्रे कथयति गरयतीति मूले पश्यामः। गुरुं गरयति नाम गुरुम् आचष्टे इत्येतस्मिन् अर्थे व्याख्याता कथयति गुरोः गर् नाम तदेव प्रियस्थिरस्फिरोरु इत्यादिसूत्रेण गर् इति आदेशः भवति। णिचि गरि इति धातुः जायते। रूपाणि कथयामः। गरयति गरयतः गरयन्ति गरयसि गरयथः गरयथः गरयामि गरयावः गरयामः आत्मनेपदपक्षे। गरयते गरयेते गरयन्ते गरयसे गरयेथे गरयध्वे गरये गरयावहे गरयामहे। ततः लिटि परस्मैपदपक्षे गरयाञ्चकार गरयाञ्चक्रतुः गरयाञ्चक्रुः गरयाञ्चकर्थ गरयाञ्चक्रतुः गरयाञ्चक्र गरयाञ्चकार गरयाञ्चक्र गरयाञ्चकृप गरयाञ्चकृम। एवं खलु। ततः भुवि लिटि गरयां बभूव गरयां बभूवतुः गरयां बभूवुः गरयां बभूविथ गरयां बभूवथुः गरयां बभूव गरयां बभूव गरयां बभूविव गरयां बभूविम। असि लिटि गरयामास गरयामासतुः गरयामासुः गरयामासिथ गरयामासथुः गरयामास गरयामास गरयामासिव गरयामासिम। आत्मनेपदपक्षे गरयाञ्चक्रे गरयाञ्चक्राते गरयाञ्चक्रिरे गरयाञ्चक्रिषे गरयाञ्चक्राथे गरयाञ्चक्रिड्भे गरयाञ्चक्रे गरयाञ्चक्रिवहे गरयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे गरयिता गरयितारौ गरयितारः गरयितासि गरयितास्थः गरयितास्थ गरयितास्मि गरयितास्वः गरयितास्मः। आत्मनेपदपक्षे गरयिता गरयितारौ गरयितारः गरयितासे गरयितासाथे गरयिताध्वे गरयिताहे गरयितास्वहे गरयितास्महे। लिटि परस्मैपदपक्षे गरयिष्यति गरयिष्यतः गरयिष्यन्ति गरयिष्यसि गरयिष्यत्थः गरयिष्यथ गरयिष्यामि गरयिष्यावः गरयिष्यामः। आत्मनेपदपक्षे गरयिष्यते गरयिष्येते गरयिष्यन्ते गरयिष्यसे गरयिष्येथे गरयिष्यध्वे गरयिष्ये गरयिष्यावहे गरयिष्यामहे। ततः लोटि परस्मैपदपक्षे गरयतु गरयतात गरयतां गरयन्तु गरय गरयतात गरयतं गरयत गरयाणि गरयाव गरयाम। आत्मनेपदपक्षे गरयतां गरयेतां गरयन्तां गरयस्व गरयेथां गरयध्वं गरयै गरयावहै गरयामहै। ततः लङि परस्मैपदपक्षे अगरयत् अगरयताम् अगरयन् अगरयः अगरयतम् अगरयत अगरयम् अगरयाव अगरयाम। आत्मनेपदपक्षे अगरयता अगरयेताम् अगरयन्त अगरयथाः अगरयेथाम् अगरयध्वम् अगरये अगरयावहि अगरयामहि। ततः वितरिणि परस्मैपदपक्षे गरयेत् गरयेतां गरयेयुः गरयेः गरयेतं गरयेत गरयेयं गरयेव गरयेम। आत्मनेपदपक्षे गरयेत गरयेयातां गरयेरन् गरयेथाः गरयेयाथां गरयेध्वं गरयेय गरयेवहि गरयेमहि। आशीलिङि परस्मैपदपक्षे गर्यात् गर्यास्तां गर्यासुः गर्याः गर्यास्तं गर्यास्त गर्यासं गर्यास्व गर्यास्म। आत्मनेपदपक्षे गरयिषीष्ट गरयिषीयास्तां गरयिषीरन् गरयिषीष्ठाः गरयिषीयास्थां गरयिषीड्भं गरयिषीय गरयिषीवहि गरयिषीमहि। ततः लुङि परस्मैपदपक्षे अजीगरत् अजीगरताम् अजीगरन् अजीगरः अजीगरतम् अजीगरत अजीगरम् अजीगराव अजीगराम। आत्मनेपदपक्षे अजीगरत अजीगरेताम् अजीगरन्त अजीगरथाः अजीगरेथाम् अजीगरध्वम् अजीगरे अजीगरावहि अजीगरामहि। ततः लृङि परस्मैपदपक्षे अगरयिष्यत् अगरयिष्यताम् अगरयिष्यन् अगरयिष्यः अगरयिष्यतम् अगरयिष्यत अगरयिष्यम् अगरयिष्याव अगरयिष्याम। आत्मनेपदपक्षे अगरयिष्यत अगरयिष्येताम् अगरयिष्यन्त अगरयिष्यथाः अगरयिष्येथाम् अगरयिष्यध्वम् अगरयिष्ये अगरयिष्यावहि अगरयिष्यामहि। अग्रे किं कथयति वृद्धं वर्षयति इति मूले अस्ति खलु। वृद्धं वर्षयति कथयति वृद्धस्य वर्षादेशो वृद्धस्य च इति ज्यादेशेन विकल्प्यते इति भावः। एवं खलु। यतः पूर्वं वृद्धम् आचष्टे इति ज्ञापयति इत्यपि आसीत् खलु। अतः विकल्प्यते अयम् आदेशः। अतः वृद्धम्
आचष्टे आचष्टे इत्येतस्मिन् अर्थे वर्षयति इति अपि रूपं भवति इति भावः। रूपाणि कथयामः। वर्षयति नाम वर्षि इति नाम धातुः अत्र भवति णन्तः, अतः अस्य वर्षयति वर्षयतः वर्षयन्ति, वर्षयसि वर्षयत्थः वर्षयथ वर्षयामि वर्षयावः वर्षयामः आत्मनेपदपक्षे। वर्षयते वर्षयेते वर्षयन्ते वर्षयसे वर्षयेथे वर्षयध्वे वर्षये वर्षयावहे वर्षयामहे। ततः डिटि परस्मैपदपक्षे वर्षयाञ्चकार वर्षयाञ्चक्रतुः वर्षयाञ्चक्रुः वर्षयाञ्चकर्थः वर्षयाञ्चक्रतुः वर्षयाञ्चक्र वर्षयाञ्चकार वर्षयाञ्चक्र वर्षयाञ्चकृव वर्षयाञ्चकृम। ततः भुविलिटि वर्षयां बभूव वर्षयां बभूवतुः वर्षयां बभूवुः वर्षयां बभूविथ वर्षयां बभूवतुः वर्षयां बभूव वर्षयां बभूव वर्षयां बभूविव वर्षयां बभूविम। असिलिटि वर्षयामास वर्षयामासतुः वर्षयामासुः वर्षयामासिथ वर्षयामासथुः वर्षयामास वर्षयामास वर्षयामासिव वर्षयामासिम। आत्मनेपदपक्षे वर्षयाञ्चक्रे वर्षयाञ्चक्राते वर्षयाञ्चक्रिरे वर्षयाञ्चकृषे वर्षयाञ्चक्राथे वर्षयाञ्चकृड्भे वर्षयाञ्चक्रे वर्षयाञ्चकृभे वर्षयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे वर्षयिता वर्षयितारौ वर्षयितारः वर्षयितासि वर्षयितास्थः वर्षयितास्थ वर्षयितास्मि वर्षयितास्वः वर्षयितास्मः। आत्मनेपदपक्षे वर्षयिता वर्षयितारौ वर्षयितारः वर्षयितासे वर्षयितासाथे वर्षयिताध्वे वर्षयिताहे वर्षयितास्वहे वर्षयितास्महे। लुटि परस्मैपदपक्षे वर्षयिष्यति वर्षयिष्यतः वर्षयिष्यन्ति वर्षयिष्यसि वर्षयिष्यत्थः वर्षयिष्यथ वर्षयिष्यामि वर्षयिष्यावः वर्षयिष्यामः। आत्मनेपदपक्षे वर्षयिष्यते वर्षयिष्येते वर्षयिष्यन्ते वर्षयिष्यसे वर्षयिष्येथे वर्षयिष्यध्वे वर्षयिष्ये वर्षयिष्यावहे वर्षयिष्यामहे। लोटि परस्मैपदपक्षे वर्षयतु वर्षयतात् वर्षयतां वर्षयन्तु वर्षय वर्षयतात् वर्षयतं वर्षयत वर्षयाणि वर्षयाव वर्षयाम। आत्मनेपदपक्षे वर्षयतां वर्षयेतां वर्षयन्तां वर्षयस्व वर्षयेथां वर्षयध्वं वर्षयै वर्षयावहै वर्षयामहै। ततः लङि परस्मैपदपक्षे अवर्षयत् अवर्षयताम् अवर्षयन् अवर्षयः अवर्षयतम् अवर्षयत अवर्षयम् अवर्षयाव अवर्षयाम। आत्मनेपदपक्षे अवर्षयता अवर्षयेताम् अवर्षयन्त अवर्षयथाः अवर्षयेथाम् अवर्षयध्वम् अवर्षये अवर्षयावहि अवर्षयामहि। तथा विधिलिङ्गि परस्मैपदपक्षे वर्षयेत् वर्षयेतां वर्षयेयुः वर्षयेः वर्षयेतं वर्षयेत वर्षयेयं वर्षयेव वर्षयेम। आत्मनेपदपक्षे वर्षयेता वर्षयेयातां वर्षयेरन् वर्षयेथाः वर्षयेयाथां वर्षयेध्वं वर्षयेय वर्षयेवहि वर्षयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे वर्ष्यात् वर्ष्यास्तां वर्ष्यासुः वर्ष्याः वर्ष्यास्तं वर्ष्यास्त वर्ष्यासं वर्ष्यास्व वर्ष्यास्म। आत्मनेपदपक्षे वर्षयिषीष्ट वर्षयिषीयास्तां वर्षयिषीरन् वर्षयिषीष्ठाः वर्षयिषीयास्थां वर्षयिषीड्भं वर्षयिषीय वर्षयिषीवहि वर्षयिषीमहि। ततः लुङि परस्मैपदपक्षे अववर्षत् अववर्षताम् अववर्षन् अववर्षः अववर्षतम् अववर्षत अववर्षम् अववर्षाव अववर्षाम। आत्मनेपदपक्षे अववर्षत अववर्षयताम् अववर्षन्त अववर्षथाः अववर्षयथाम् अववर्षध्वम् अववर्षे अववर्षावहि अववर्षामहि। ततः लृङि परस्मैपदपक्षे अवर्षयिष्यत् अवर्षयिष्यताम् अवर्षयिष्यन् अवर्षयिष्यः अवर्षयिष्यतम् अवर्षयिष्यत अवर्षयिष्यम् अवर्षयिष्याव अवर्षयिष्याम। आत्मनेपदपक्षे अवर्षयिष्यत अवर्षयिष्येताम् अवर्षयिष्यन्त अवर्षयिष्यथाः अवर्षयिष्येथाम् अवर्षयिष्यध्वम् अवर्षयिष्ये अवर्षयिष्यावहि अवर्षयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे कथयति तृप्रं त्रपयति। व्याख्याता कथयति तृप्रस्य तृप आदेशः अदुपदः नाम अयम् आदेशः अदुपदः। कथयति संज्ञापूर्वकत्वान् विधिः संज्ञापूर्वकः विधिरनित्यः इति खलु उच्यते। अतः अत्र वृद्धिः न भवति इति भावः। त्रपि इति धातुः जायते। अस्य रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे त्रपयति त्रपयतः त्रपयन्ति त्रपयसि त्रपयत्थः त्रपयथ त्रपयामि त्रपयावः त्रपयामः। आत्मनेपदपक्षे त्रपयते त्रपयेते त्रपयन्ते त्रपयसे त्रपयेथे त्रपयध्वे त्रपये त्रपयावहे त्रपयामहे।
ततः लिटि परस्मैपदपक्षे त्रपयाञ्चकार त्रपयाञ्चक्रतुः त्रपयाञ्चक्रुः त्रपयाञ्चकर्थ त्रपयाञ्चक्रतुः त्रपयाञ्चक्र त्रपयाञ्चकार त्रपयाञ्चक्र त्रपयाञ्चकृव त्रपयाञ्चकृम ततः भुविलिटि त्रपयां बभूव त्रपयां बभूवतुः त्रपयां बभूवुः त्रपयां बभूविथ त्रपयां बभूवधुः त्रपयां बभूव त्रपयां बभूव त्रपयां बभूविव त्रपयां बभूविम आत्मनेपदपक्षे त्रपयामास त्रपयामासतुः त्रपयामासुः त्रपयामासिथ त्रपयामासधुः त्रपयामास त्रपयामास त्रपयामासिव त्रपयामासिम इति असिलिटि आत्मनेपदपक्षे पुनः वदामः त्रपयाञ्चक्रे त्रपयाञ्चक्राते त्रपयाञ्चक्रिरे त्रपयाञ्चकृषे त्रपयाञ्चक्राथे त्रपयाञ्चकृड्वे त्रपयाञ्चक्रे त्रपयाञ्चकृवहे त्रपयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे त्रपयिता त्रपयितारौ त्रपयितारः त्रपयितासि त्रपयितास्थः त्रपयितास्थ त्रपयितास्मि त्रपयितास्वः त्रपयितास्मः ततः आत्मनेपदपक्षे त्रपयिता त्रपयितारौ त्रपयितारः त्रपयितासे त्रपयितासाथे त्रपयिताद्भे त्रपयिताहे त्रपयितास्वहे त्रपयितास्महे लुटि परस्मैपदपक्षे त्रपयिष्यति त्रपयिष्यतः त्रपयिष्यन्ति त्रपयिष्यसि त्रपयिष्यथः त्रपयिष्यथ त्रपयिष्यामि त्रपयिष्यावः त्रपयिष्यामः आत्मनेपदपक्षे त्रपयिष्यते त्रपयिष्येते त्रपयिष्यन्ते त्रपयिष्यसे त्रपयिष्येथे त्रपयिष्यद्भे त्रपयिष्ये त्रपयिष्यावहे त्रपयिष्यामहे लोटि परस्मैपदपक्षे त्रपयतु त्रपयता त्रपयतां त्रपयन्तु त्रपय त्रपयता त्रपयतं त्रपयत त्रपयाणि त्रपयाव त्रपयाम आत्मनेपदपक्षे त्रपयतां त्रपयेतां त्रपयन्तां त्रपयस्व त्रपयेतां त्रपयध्वं त्रपयै त्रपयावहै त्रपयामहै ततः लङि परस्मैपदपक्षे अत्रपयत् अत्रपयताम् अत्रपयन् अत्रपयः अत्रपयतम् अत्रपयत अत्रपयम् अत्रपयाव अत्रपयाम आत्मनेपदपक्षे अत्रपयता अत्रपयेताम् अत्रपयन्त अत्रपयथाः अत्रपयेथाम् अत्रपयध्वम् अत्रपये अत्रपयावहि अत्रपयामहि विधिलिङि परस्मैपदपक्षे त्रपये त्रपयेतां त्रपयेयुः त्रपयेह त्रपयेतं त्रपयेत त्रपयेयं त्रपयेव त्रपयेम आत्मनेपदपक्षे त्रपयेत त्रपयेयातां त्रपयेरन् त्रपयेथाः त्रपयेयाथां त्रपयेध्वं त्रपयेय त्रपयेवहि त्रपयेमहि ततः आशीलिङि परस्मैपदपक्षे त्रप्या त्रप्यास्तां त्रप्यासुः त्रप्याः त्रप्यास्तं त्रप्यास्त त्रप्यासन् त्रप्यास्व त्रप्यास्म आत्मनेपदपक्षे त्रपयिषीष्ठ त्रपयिषीयास्तां त्रपयिषीरन् त्रपयिषीष्ठाः त्रपयिषीयास्थां त्रपयिषीढ्वं त्रपयिषीय त्रपयिषीवहि त्रपयिषीमहि लुङि परस्मैपदपक्षे अतत्रपत् अतत्रपत्ताम् अतत्रपन् अतत्रपः अतत्रपतम् अतत्रपत अतत्रपम् अतत्रपाव अतत्रपाम आत्मनेपदपक्षे अतत्रपत अतत्रपेताम् अतत्रपन्त अतत्रपथाः अतत्रपेथाम् अतत्रपध्वम् अतत्रपे अतत्रपावहि अतत्रपामहि लृङि परस्मैपदपक्षे अत्रपयिष्यत् अत्रपयिष्यताम् अत्रपयिष्यन् अत्रपयिष्यः अत्रपयिष्यतम् अत्रपयिष्यत अत्रपयिष्यम् अत्रपयिष्याव अत्रपयिष्याम आत्मनेपदपक्षे अत्रपयिष्यत अत्रपयिष्येताम् अत्रपयिष्यन्त अत्रपयिष्यथाः अत्रपयिष्येथाम् अत्रपयिष्यध्वम् अत्रपयिष्ये अत्रपयिष्यावहि अत्रपयिष्यामहि ततः अग्रे कथयति व्याख्याता किं कथयति संज्ञापूर्वत्वान् न वृद्धिः गरयति इत्यादि अस्तु तत्तु उक्तं त्रापयति इति क्वचित् पाठः क्वचित् त्रापयति इत्यपि पाठः दृश्यते मूले इति भावः अस्तु अग्रे कथयति दीर्घं द्राघयति इति कथयति दीर्घस्य द्राघादेशः केन तदेव प्रियस्थिरस्फुरोरु इत्यादि सूत्रद्वारा अतः द्राघ इति आदेशे सति णिचि तिलोपे च सति द्राघि इति अत्र रूपं भवति रूपाणि कथयामः द्राघयति द्राघयतः द्राघयन्ति द्राघयसि द्राघयर्थः द्राघयथ द्राघयामि द्राघयावः द्राघयामः आत्मनेपदपक्षे द्राघयते द्राघयेते द्राघयन्ते द्राघयसे द्राघयेथे द्राघयध्वे द्राघये द्राघयावहे द्राघयामहे लिटि परस्मैपदपक्षे द्राघयाञ्चकार द्राघयाञ्चक्रतुः द्राघयाञ्चक्रुः द्राघयाञ्चकर्थ द्राघयाञ्चक्रतुः द्राघयाञ्चक्र द्राघयाञ्चकार द्राघयाञ्चक्र द्राघयाञ्चकृप द्राघयाञ्चकृम भुविलिटि
द्राघयां बभूव द्राघयां बभूवतुः द्राघयां बभूवुः द्राघयां बभूविथ द्राघयां बभूवतुः द्राघयां बभूव द्राघयां बभूव द्राघयां बभूविव द्राघयां बभूविम। ततः असिलिटि द्राघयामास द्राघयामासतुः द्राघयामासुः द्राघयामासिथ द्राघयामासथुः द्राघयामास द्राघयामास द्राघयामासिव द्राघयामासिम। आत्मनेपदपक्षे द्राघयाञ्चक्रे द्राघयाञ्चक्राते द्राघयाञ्चक्रिरे द्राघयाञ्चक्रिषे द्राघयाञ्चक्राथे द्राघयाञ्चक्रिड्भे द्राघयाञ्चक्रे द्राघयाञ्चक्रिवहे द्राघयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे द्राघयिता द्राघयितारौ द्राघयितारः द्राघयितासि द्राघयितास्थः द्राघयितास्था द्राघयितास्मि द्राघयितास्वः द्राघयितास्मः। आत्मनेपदपक्षे द्राघयिता द्राघयितारौ द्राघयितारः द्राघयितासे द्राघयितासाथे द्राघयिताद्भे द्राघयिताहे द्राघयितास्वहे द्राघयितास्महे। लृटि परस्मैपदपक्षे द्राघयिष्यति द्राघयिष्यतः द्राघयिष्यन्ति द्राघयिष्यसि द्राघयिष्यत्थः द्राघयिष्यथ द्राघयिष्यामि द्राघयिष्यावः द्राघयिष्यामः। आत्मनेपदपक्षे द्राघयिष्यते द्राघयिष्येते द्राघयिष्यन्ते द्राघयिष्यसे द्राघयिष्येथे द्राघयिष्यद्भे द्राघयिष्ये द्राघयिष्यावहे द्राघयिष्यामहे। लोटि परस्मैपदपक्षे द्राघयतु द्राघयता द्राघयतां द्राघयन्तु द्राघयता द्राघय द्राघयता द्राघयतं द्राघयत द्राघयाणि द्राघयाव द्राघयाम। आत्मनेपदपक्षे द्राघयतां द्राघयतां द्राघयेतां द्राघयन्तां द्राघयस्व द्राघयेथां द्राघयध्वं द्राघयै द्राघयावहै द्राघयामहै। लङि परस्मैपदपक्षे अद्राघयत् अद्राघयताम् अद्राघयन् अद्राघयः अद्राघयतम् अद्राघयत अद्राघयम् अद्राघयाव अद्राघयाम। आत्मनेपदपक्षे अद्राघयता अद्राघयेताम् अद्राघयन्त अद्राघयथाः अद्राघयेथाम् अद्राघयध्वम् अद्राघये अद्राघयावहे वहि अद्राघयामहि। ततः विधिलिङ्गे परस्मैपदपक्षे द्राघये द्राघयेतां द्राघयेयुः द्राघयेः द्राघयेतं द्राघयेत द्राघयेयं द्राघयेव द्राघयेम। आत्मनेपदपक्षे द्राघयेता द्राघयेयातां द्राघयेरन् द्राघयेथाः द्राघयेयाथां द्राघयेध्वं द्राघयेय द्राघयेवहि द्राघयेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे द्राघ्यात् द्राघ्यास्तां द्राघ्यासुः द्राघ्याः द्राघ्यास्तं द्राघ्यास्ता द्राघ्यासन् द्राघ्यास्व द्राघ्यास्म। आत्मनेपदपक्षे द्राघयिषीष्ट द्राघयिषीयास्तां द्राघयिषीरन् द्राघयिषीष्ठाः द्राघयिषीयास्थां द्राघयिषीढ्वं द्राघयिषीय द्राघयिषीवहि द्राघयिषीमहि। ततः लुङि परस्मैपदपक्षे अदद्रघत् अदद्रघताम् अदद्रघन् अदद्रघः अदद्रघतम् अदद्रघत अदद्रघम् अदद्रघाव अदद्रघम। आत्मनेपदपक्षे अदद्रघत अदद्रघेताम् अदद्रघन्त अदद्रघथाः अदद्रघेथाम् अदद्रघध्वम् अदद्रघे अदद्रघावहि अदद्रघामहि। ततः लृङि परस्मैपदपक्षे अद्राघयिष्यत् अद्राघयिष्यताम् अद्राघयिष्यन् अद्राघयिष्यः अद्राघयिष्यतम् अद्राघयिष्यत अद्राघयिष्यम् अद्राघयिष्याव अद्राघयिष्याम। आत्मनेपदपक्षे अद्राघयिष्यत अद्राघयिष्येताम् अद्राघयिष्यन्त अद्राघयिष्यथाः अद्राघयिष्येथाम् अद्राघयिष्यध्वम् अद्राघयिष्ये अद्राघयिष्यावहि अद्राघयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे कथयति मूले व्याख्याता कथयति वृन्दयति इति मूले कथयति वृन्दारकं वृन्दयति अर्थात् वृन्दारकम् आचष्टे। ततः कथयति वृन्दारकस्य वृन्दादेशः इति। वृन्दारक इति शब्दस्य वृन्द इति आदेशः भवति णिचि परतः अलोपे च सति वृन्दि इति धातुः जायते। रूपाणि कथयामः। लटि परस्मैपदपक्षे वृन्दयति वृन्दयतः वृन्दयन्ति वृन्दयसि वृन्दयत्थः वृन्दयथ वृन्दयामि वृन्दयावः वृन्दयामः। आत्मनेपदपक्षे वृन्दयते वृन्दयेते वृन्दयन्ते वृन्दयसे वृन्दयेथे वृन्दयध्वे वृन्दये वृन्दयावहे वृन्दयामहे। ततः लीटि परस्मैपदपक्षे वृन्दयाञ्चकार वृन्दयाञ्चक्रतुः वृन्दयाञ्चक्रुः वृन्दयाञ्चकर्थः वृन्दयाञ्चक्रतुः वृन्दयाञ्चक्र
वृन्दयाञ्चकार वृन्दयाञ्चकर वृन्दयाञ्चकृव वृन्दयाञ्चकृम भुविरिटि वृन्दयां बभूव वृन्दयां बभूवतुः वृन्दयां बभूवुः वृन्दयां बभूविथ वृन्दयां बभूवथुः वृन्दयां बभूव वृन्दयां बभूव वृन्दयां बभूविव वृन्दयां बभूविम असिरिटि वृन्दयामास वृन्दयामासतुः वृन्दयामासुः वृन्दयामासिथ वृन्दयामासथुः वृन्दयामास वृन्दयामास वृन्दयामासिव वृन्दयामासिम आत्मनेपदपक्षे वृन्दयाञ्चक्रे वृन्दयाञ्चक्राते वृन्दयाञ्चक्रिरे वृन्दयाञ्चकृषे वृन्दयाञ्चक्राथे वृन्दयाञ्चकृड्भे वृन्दयाञ्चक्रे वृन्दयाञ्चकृवहे वृन्दयाञ्चकृमहे ततः लुटिपरस्मैपदपक्षे वृन्दयिता वृन्दयितारौ वृन्दयितारः वृन्दयितासि वृन्दयितास्थः वृन्दयितास्थ वृन्दयितास्मि वृन्दयितास्वः वृन्दयितास्मः आत्मनेपदपक्षे वृन्दयिता वृन्दयितारौ वृन्दयितारः वृन्दयितासे वृन्दयितासाथे वृन्दयिताध्वे वृन्दयिताहे वृन्दयितास्वहे वृन्दयितास्महे लृटि परस्मैपदपक्षे वृन्दयिष्यति वृन्दयिष्यतः वृन्दयिष्यन्ति वृन्दयिष्यसि वृन्दयिष्यत्थः वृन्दयिष्यथ वृन्दयिष्यामि वृन्दयिष्यावः वृन्दयिष्यामः आत्मनेपदपक्षे वृन्दयिष्यते वृन्दयिष्येते वृन्दयिष्यन्ते वृन्दयिष्यसे वृन्दयिष्येथे वृन्दयिष्यध्वे वृन्दयिष्ये वृन्दयिष्यावहे वृन्दयिष्यामहे लोटि परस्मैपदपक्षे वृन्दयतु वृन्दयतात् वृन्दयतां वृन्दयन्तु वृन्दय वृन्दयतात् वृन्दयतं वृन्दयत वृन्दयानि वृन्दयाव वृन्दयाम आत्मनेपदपक्षे वृन्दयतां वृन्दयेतां वृन्दयन्तां वृन्दयस्व वृन्दयेथां वृन्दयध्वं वृन्दयै वृन्दयावहै वृन्दयामहै लङि परस्मैपदपक्षे अवृन्दयत् अवृन्दयताम् अवृन्दयन् अवृन्दयः अवृन्दयतम् अवृन्दयत अवृन्दयम् अवृन्दयाव अवृन्दयाम आत्मनेपदपक्षे अवृन्दयता अवृन्दयेताम् अवृन्दयन्त अवृन्दयथाः अवृन्दयेथाम् अवृन्दयध्वम् अवृन्दये अवृन्दयावहि अवृन्दयामहि ततः विधिलिङ्गि परस्मैपदपक्षे वृन्दयेत् वृन्दयेतां वृन्दयेयुः वृन्दयेः वृन्दयेतं वृन्दयेत वृन्दयेयं वृन्दयेव वृन्दयेम आत्मनेपदपक्षे वृन्दयेता वृन्दयेयातां वृन्दयेरन् वृन्दयेथाः वृन्दयेयाथां वृन्दयेध्वं वृन्दयेय वृन्दयेवहि वृन्दयेमहि ततः आशीलिङ्गि परस्मैपदपक्षे वृन्द्यात् वृन्द्यास्तां वृन्द्यासुः वृन्द्याः वृन्द्यास्तं वृन्द्यास्थ वृन्द्यासं वृन्द्यास्व वृन्द्यास्म आत्मनेपदपक्षे वृन्दयीषीष्ट वृन्दयीषीयास्तां वृन्दयीषीरन् वृन्दयीषीष्ठाः वृन्दयीषीयास्थां वृन्दयीषीढ्वं वृन्दयीषीय वृन्दयीषीवहि वृन्दयीषीमहि ततः लुङि परस्मैपदपक्षे अववृन्दत् अववृन्दताम् अववृन्दन् अववृन्दः अववृन्दतम् अववृन्दत अववृन्दम् अववृन्दाव अववृन्दाम आत्मनेपदपक्षे अववृन्दत अववृन्देताम् अववृन्दन्त अववृन्दथाः अववृन्देथाम् अववृन्दध्वम् अववृन्दे अववृन्दावहि अववृन्दामहि लृङि परस्मैपदपक्षे अवृन्दयिष्यत् अवृन्दयिष्यत् अवृन्दयिष्यताम् अवृन्दयिष्यन् अवृन्दयिष्यः अवृन्दयिष्यतम् अवृन्दयिष्यत अवृन्दयिष्यम् अवृन्दयिष्याव अवृन्दयिष्याम आत्मनेपदपक्षे अवृन्दयिष्यत अवृन्दयिष्येताम् अवृन्दयिष्यन्त अवृन्दयिष्यथाः अवृन्दयिष्येथाम् अवृन्दयिष्यध्वम् अवृन्दयिष्ये अवृन्दयिष्यावहि अवृन्दयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति व्याख्याताग्रे कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां नामधातुक्रिया समाप्ता इति मूले च इति तिङन्ते नामधातुप्रकरणम् एवञ्च मित्राणि नामधातुप्रकरणमिदं सम्पन्नताङ्गतं सम्पन्नताञ्च गतम् अस्य प्रकरणस्य सम्पन्नताञ्च गतः अस्य प्रकरणस्य 27तमः एषः पाठः मङ्गलं कुर्मः प्रकरणम् उपसंहरामः श्रौत्रारहन्ती चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यवणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च प्रकरणमिदं सम्पन्नताङ्गतम् अग्रिमं प्रकरणमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।